सूर्यदेव का यह मंत्र 7 सेकेंड भी बजाकर सुन लिया तो आप 7 जन्म तक अमीर बने रहेंगे। भक्तों, क्या आपने कभी गौर किया है कि हर सुबह की पहली किरण धरती पर आने से पहले आपके भाग्य की रेखाओं को छूती है? यही कारण है कि सूर्यदेव को त्रैलोक्य के दीपक कहा गया है। वे हमारे जीवन के नियंता, धन के दाता और कर्म के साक्षी हैं। बिना सूर्य की कृपा के न धन है, न सफलता और न ही स्वास्थ्य। पुराणों में कहा गया है कि जो भी व्यक्ति सूर्य देव को प्रसन्न कर लेता है उसके घर आंगन में कभी दरिद्रता नहीं ठहर सकती। अब जरा सा सोचिए कि जब एक साधारण सा दीपक अंधकार को मिटाकर रोशनी फैला सकता है तो फिर करोड़ों किरणों के स्वामी, भविष्य को चमकाने वाले सूर्य देव आपके जीवन में क्या नहीं दे सकते हैं। भक्तों, इसलिए आज मैं जिस मंत्र का उच्चारण पाठ करने जा रहा हूँ वह कोई साधारण मंत्र नहीं, बल्कि यह सूर्य देव का धन आकर्षण महामंत्र है। आप भी सही कर्म करते हुए नित्य दिन जब भी आपको समय मिले इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुनकर सूर्य देव की कृपा से 7 जन्मों तक गरीबी से दूर रहकर अमीरी की जिंदगी जी सकते हैं। भक्तों, अभी से सुनना प्रारंभ करें। सूर्य देव 7 सेकेंड में आपको अमीर बनाने वाली ऊर्जा प्रदान करना शुरू कर देंगे। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्य भावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसमयोगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। तेजस्विनं तापसं योगिनं च दिव्यं प्रभुं रश्मिमन्तं नमामि। नित्यं सुतप्तं परमाराध्यभावं सर्वार्थदं धनदं सौख्यदं च। ॐ ह्रीं भानवे अर्चिताय कोटि धन लाभ प्रदायिने स्वाहा। अगर आप सूर्य देव की कृपा से हमेशा धन दौलत से परिपूर्ण रहना चाहते हैं तो इस मंत्र पाठ को 108 दिन तक नित्य दिन बजाकर एक बार पूरा सुने। वीडियो को लाइक और शेयर करें, चैनल को सब्सक्राइब करें और इस दरबार की घंटी को अपने जीवन में एक बार जरूर बजा दें। भक्तों, धैर्य रखें और अपना कर्म भी सही रखें। सूर्य देव की कृपा से आप हमेशा सुखी रहेंगे।